नमः श्रीयतिराजाय विवेकानन्दसूरये सच्चित्सुखस्वरूपाय स्वामिने तापहारिणे स्वामिने तापहारिणे। ओम सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ओम शांति शांति शांतिः। पूर्वस्यां कक्षायां ब्रह्मलक्षणमस्माभिः दृश्यमानमासीत्। तत्र सत्यं ब्रह्म ज्ञानं ब्रह्म अनन्तं ब्रह्म इति लक्षणस्य निर्वचनं कृतं। तत्र सत्यमिति यद्रूपे सत्यस्य लक्षणम् उच्यते। सत्यमिति यद्रूपेण यन्निश्चितं तद्रूपं न व्यभिचरति तत्सत्यम्। यद्रूपेण निश्चितं यत् तद्रूपं व्यभिचरत् तदनृतम् उच्यते इति तत्र लक्षणमुक्तम्। यद्रूपेण यन्निश्चितं तद्रूपं न व्यभिचरति। यथा रज्जुत्वेन रूपेण यन्निश्चितं रज्ज्वात्मकं वस्तु तन्न कदापि अवस्तु भवति, अर्थात् कदापि रज्जुत्वं न परित्यजति। अतः रज्जुत्वमेव रज्जुत्वस्यैव सत्यत्वम् इत्यर्थः। अतः यद्रूपेण रज्जुत्वरूपेण रज्जुः सत्या, न तु सर्पत्वेन रूपेण। सर्पत्वं तत्र आरोप्यते, किन्तु तत् सर्पत्वेन रूपेण निश्चितं सत् तत् व्यभिचरत्, अर्थात् तेनैव रूपेण सर्वदा अनुभूयते इति न। बाधकज्ञानं यदा भवति नायं सर्पः किन्तु रज्जुः इति, तदानीं बाधकज्ञानेन आरोपितस्य बाधो भवति। तर्हि आरोपितांशनिराकरणद्वारा विद्यते यत् अधिष्ठानं तस्य ज्ञानं भवति। तदानीम् इदं न रजतम् अथवा अयं न सर्पः इति ज्ञानद्वारा ज्ञानसहिततया इयं रज्जुः इति ज्ञानं भवति। तत्र रज्जौ या रज्जत्वबुद्धिः सा कदापि न व्यभिचरति। बुद्धिर्नाम तत्र रज्जुत्वं न कदापि व्यभिचरति इति, अत एव तस्य सत्यत्वं। सर्पत्वं तु व्यभिचरति। सर्पत्वम् आरोप्यते चेत् तद् आरोपितत्वादेव अध्यस्तमित्युच्यते। अध्यस्तत्वादेव तत् बाधकज्ञानेन निवर्तते। निवर्तते इत्युक्ते अर्थः तद् व्यभिचरति इत्यर्थः। सर्वदा तेनैव रूपेण एकेनैव रूपेण तन्नानुभूयते इत्यर्थः। अतः यद्रूपेण यद् निश्चितं तद्रूपं न व्यभिचरति तत् सत्यम्। तर्हि तस्य विपरीत स्वरूपत्वम् उच्यते। यद्रूपेण निश्चितं यत् तद्रूपं व्यभिचरत् तदनृतम् इत्युच्यते। अर्थात् कादाचित्कत्वम् इत्यर्थः। कदाचिदेव तथा ज्ञायते। नाम सर्पः अयं सर्पः इति ज्ञानं भवति रज्जौ। तदानीं भ्रमः इत्युच्यते, वस्तुतः भ्रमज्ञानं तत्। तर्हि सर्पत्वेन दृष्टा या रज्जुः तत् सर्पत्वं जहाति। कदा जहाति इति चेत् यदा बाधकज्ञानं भवति, अधिष्ठानज्ञानं भवति, अत्र सर्पो नास्ति अपि तु रज्जुरेव इति, तदानीं तस्यां रज्जौ अथवा इदं पदार्थे इत्युच्यते, तस्मिन् सर्पत्वं न भवति। पूर्वमपि नासीत् किन्तु आरोपितमासीत्। अत एव तस्य कादाचित्कं रूपम् इत्युच्यते। अत एव तदनृतम्। यत् कादाचित्कं तदनृतम् इत्युच्यते। अनृतं तत् नाम सर्वदा विद्यमानं न इत्यर्थः। कदाचित् किं भवति,
अधिष्ठानज्ञानानन्तरमपि कदाचित् किं भवति आरोपणीयं यद् वर्तते अथवा आरोप्यपदार्थः यः वर्तते सः अनुवर्तते अथवा तत्र भ्रमः अनुवर्तते इत्यर्थः। यथा तत्र दर्पणे मुखं नास्तीति ज्ञानानन्तरमपि नाम मम मुखं मम ग्रीवायामेव वर्तते न तु दर्पणे इति निश्चयात्मकं ज्ञानं वर्तते चेदपि तत्र दर्पणे मुखं तु दृश्यते तदैव विक्षेपः इत्युच्यते। तथा च विक्षेपः कदाचित् अनुवर्तते तत्र आवरणं तु नश्यति इत्यपि कुत्रचित् वर्तते। अतः बाधकज्ञानानन्तरं भ्रमः बाध्यते इति तु सर्वेषाम् अनुभवे वर्तते। अत एव यद्यत् आरोपितं भवति तत्सर्वमपि तत्र कादाचित्कमेव वर्तते, कदाचिदेव अनुभूयते। यथा इदानीं देहादिषु आत्मत्वभ्रमः यद्यपि ब्रह्मज्ञानपर्यन्तम् अनुवर्तते तथापि तस्य बाध्यत्वं तु अस्ति। अतः यद् बाध्यते तदेव अनृतं, यन्न बाध्यते कदापि तत् सत्यमित्युच्यते। तदेव अत्र एवं रूपेण उक्तं यद्रूपेण यन्निश्चितं तद्रूपं न व्यभिचरति तत्सत्यम्। यद्रूपेण निश्चितं यत् नाम यद्रूपेण निश्चितं यत् इत्यनेन इदानीं किमुच्यते? सर्पत्वं। सर्पत्वेन रूपेण एवं खलु, सर्पत्वेन रूपेण तत्र रज्जौ निश्चयः जातः, अयं सर्पः इति निश्चयः जातः, तेन रूपेण निश्चितं यत् तद्रूपं व्यभिचरत्। तद्रूपं व्यभिचरति। यथा इदानीं सर्पत्वं नास्ति रज्जौ, अत एव रज्जुः सर्पत्वं जहाति बाधकज्ञानानन्तरम्, अत एव तदनृतम् इत्युच्यते। अतः विकारः अनृतम्। एतेन किं ज्ञायते? विकारः भवति अनृतं विकारः। विकारो नाम तदनृतं बाध्यते अनन्तरं तत् एवं नास्तीति व्यभिचरति। अतः विकारः कार्यभूतः सः। तथा च श्रुतिप्रमाणं प्रदर्शयन्ति वाचारम्भणं विकारो नामधेयं मृत्तिकेत्येव सत्यम् इति। छान्दोग्यषष्ठाध्याये अयं विषयः आगतः। तत्र सदेव सौम्यदमग्रासीद् एकमेवाद्वितीयम् इति तत्र सतः एकमेवाद्वितीयत्वप्रदर्शनाय अद्वितीयत्वप्रदर्शनाय सद्विद्याप्रकरणम् आगतमस्ति। तत्र एकविज्ञानेन सर्वविज्ञानं प्रस्तूय अत्र दृष्टान्तत्रयं दीयते। यथा मृत्तिका अनन्तरं घटः, अनयोर्मध्ये कार्यकारणभावो वर्तते। मृत्तिकातः मृत्तिकारूप उपादानकारणात् घटरूपकार्यम् उत्पन्नमस्ति। इदं च कार्यम् अनृतं वर्तते। मृत्तिका एव सत्या। कुतः? यतः त्रिष्वपि कालेषु मृत्तिकैव वर्तते घटापेक्षया। तथा च घटः इत्युक्ते मृत्तिकारूपकारणस्य नामरूपात्मना व्याकृतभाव एव। तथा च घट इति नाम घटस्य रूपं तदेव व्याकृतमस्ति। तादृशरूपत्वमेव कार्यस्य। तद्विना वस्तुतः घटस्य सत्त्वमेव भवितुं नार्हति। घट इति नाम घटस्य रूपञ्च यदि नास्ति तदानीं तद् यदि नश्यति तदानीं तद् मृत्तिकैव भवति पुनः। तर्हि घटस्य सृष्टेः प्रागपि इदं नाम इदञ्च रूपं नासीत्। नाशानन्तरमपि पुनः यदा मृद्भावं प्राप्नोति ततः परमपि घटः इति व्यवहारः नास्ति। अनन्तरं घटस्य रूपमपि न भवति। तर्हि सृष्टिर्नामका नामरूपयोः व्याकरणमेव सृष्टिः। तर्हि तद्विना नाम च रूपञ्च तयोर्विना कार्यमिति किञ्चित् नास्ति। कार्यस्य स्वातन्त्र्येण सत्ता न वर्तते। तर्हि सृष्टिस्थितिलयेष्वपि त्रिष्वपि कालेषु विद्यमानं कारणमेव। अतः मृत्तिकेत्येव सत्यम्। तर्हि कार्यस्य किं रूपं? सत्यत्वं तु कारणस्य उक्तं। तर्हि कार्यस्य किं रूपत्वम् इति चेत् वाचारम्भणं विकारः इत्युक्तम्। वाचारम्भणं नाम केवलं वागेव आलम्बनं तस्य, न शब्द एव विषयः तस्य, न तु वस्तुतः वस्तु वर्तते इत्यर्थः। अतः वाचारम्भणं वागेव आलम्बनं तस्य, न तु वस्तु वर्तते किञ्चित्। तथा च किं जातं? तस्य अनृतत्वं विकारः इति शब्देन तदुच्यते। वाचारम्भणं विकारः नामधेयं मृत्तिका इत्येव सत्यम् इत्यनेन कार्यस्य मिथ्यात्वं कारणस्य सत्यत्वं प्रतिपादितमस्ति। एवं सदेव सत्यम् इत्यवधारणात् तत्र छान्दोग्यषष्ठाध्याये सदेव सत्यम् इत्युक्तम्। कथं स आदेशो भवति इति
तत्र श्वेतकेतुना पृष्टः पिता वदति एवं सौम्य स आदेशो भवति। तत्र आदेशः नाम आदिश्यते उपदिश्यते इत्यादेशः। तत्र आदेशः नाम सच्छब्दवाच्यः परमात्मा एव। एवं सौम्य स आदेशो भवति इत्युक्ते तस्य परमात्मनः एवं रूपं स्वरूपं भवति इत्यर्थः। यथा मृदादीनां सत्यत्वं तद्वत् अस्य परब्रह्मण सच्छब्दवाच्यस्य ब्रह्मणः अपि सत्यत्वम् इत्यर्थः। तर्हि विकारः कः इति चेत् ब्रह्मभिन्नः प्रपञ्चः अथवा ब्रह्मभिन्नत्वेन ज्ञायमानः यः प्रपञ्चः सः तत्र यथा मृदः विकारः घटः अनृतः तद्वत् प्रपञ्चोऽपि अनृतः इत्यर्थः। अथवा विकारभूतः प्रपञ्चः अत एव प्रपञ्चः मिथ्या इति तत्र निरूपितम्। एवं विकारस्य अनृतत्वं कारणस्य सत्यत्वं च प्रसादितं तत्र छान्दोग्ये। अतः एवं सदैव सत्यम् इत्यवधारणात् अतः सत्यं ब्रह्म इति ब्रह्म विकारान् निवर्तयति। तथा च अत्र सत्यमिति यत् विशेषणं वर्तते लक्षणघटितं तत् अनृतं व्यावर्तयति। तथा च सत्यं ब्रह्म इत्यनेन असत्यं न ब्रह्म तथा च ब्रह्म भिन्न असत् पदार्थस्य व्यावर्तनं करोति इदं विशेषणम्। सत्यं ब्रह्म इति ब्रह्म विकारान् निवर्तयति। अतः कारणत्वं प्राप्तं ब्रह्मणः। तर्हि इदानीं किं प्राप्तं? सत्यत्वं कारणस्य मिथ्यात्वं विकारस्य चेत् प्रपञ्चस्य अनृतत्वं वदति श्रुतिः। तर्हि ब्रह्म कारणमिति जातं। कार्यकारणयोः तत्र दृष्टान्तः कथमस्ति? मृत्तिकेत्येव सत्यमित्यस्ति। मृत्तिका कारणभूता। तर्हि कारणस्य सत्यत्वं वदत्या श्रुत्या कार्यस्य विकारत्वम् उक्तं। तर्हि कार्यकारणयोः कार्यस्य मिथ्यात्वम् अथवा अनृतत्वं कारणस्य सत्यत्वम् इत्युक्तं भवति। एतावता अत्र दार्ष्टान्तिके किं प्राप्तमिति चेत् ब्रह्म जगतः कारणम् अतः ब्रह्मणः एव सत्यत्वं प्रपञ्चस्य मिथ्यात्वम् इत्युक्तं भवति। अस्तु प्रपञ्चस्य सत्यात्वं ब्रह्मणस्तु कारणत्वं प्राप्तं। तथा च किं जातम्? अतः कारणत्वं प्राप्तं ब्रह्मणः। विकारस्य सत्यत्व अभावात् कारणस्य सत्यत्वं वर्तते इत्यतः कारणत्वं प्राप्तम् इदानीं ब्रह्म। ब्रह्म सत्यम् इत्युक्ते कोऽर्थः? इदानीं सत्यं कारणमेव भवति। यतः उपनिषदा एव दृष्टान्तः प्रदर्शितः। तदनु किं वक्तुं शक्यते? यत् सत्यमित्युच्यते तत् कारणमेव। कार्यकारणयोर्मध्ये कारणस्यैव सत्यत्वमिति कृत्वा सत्यं ब्रह्म इति वाक्यं दृष्ट्वा ब्रह्मणः कारणत्वं ज्ञायते। ब्रह्मणः सत्यत्वं तु ज्ञायते, अनृतादि भेदः अपि ज्ञायते, किञ्च ब्रह्मणः कारणत्वमपि ज्ञायते। तेन किम् इति चेत् कारणस्य च कारकत्वम्। कारणस्य च कारकत्वम् अर्थात् यत् कारणं तत् कर्त्रादिकारकेषु अन्यतमं भवति। यत् कारणं तत् कर्त्रादि अनेकानि कारणानि वर्तन्ते, कारकाणि वर्तन्ते। कर्तृकारकं, क्रिया अनन्तरं करणं, कर्म इत्येवं रूपेण नैकानि कारकाणि सन्ति। तर्हि यत् कारणं तत् कर्त्रादिकारकेषु अन्यतमं भवति। तर्हि इदानीं संशयः कः इति चेत् आक्षेपः कः भवितुमर्हति इति चेत् ब्रह्म सत्यम् इत्युक्ते सति ब्रह्मणः कारणत्वं ज्ञायते। अतः यद्यत् कारणं तत्तत् कर्त्रादिकारक अन्यतममिति कृत्वा ब्रह्मणः इदानीं कारकत्वं प्राप्तं। कारणस्य च कारकत्वं वस्तुत्वात् मृद्वदचिद्रूपता च प्राप्ता। इदानीं केवलं सत्यं ब्रह्म इत्युक्ते सति एते दोषाः भवन्ति इत्यर्थः। दोषाः नाम एवम् आक्षेप्तुम् अवसरः प्राप्यते। केवलं सत्यं ब्रह्म इत्युक्ते सति तर्हि तद् ब्रह्म कारणमिति ज्ञायते। कारणमित्यत एव तत् कारकेषु अन्यतमं भवति। अस्तु इति चेत् न केवलं तत् अपि च द्वितीयः अपि दोषः भवति वस्तुत्वात्। ब्रह्म वस्तु इति ज्ञायते, यतः सत्यं तत् यत् सत्यं तद्वस्तु। तर्हि वस्तुत्वादेव तस्य अचिद्रूपता अपि प्राप्ता। नाम यथा वस्तुत्वादेव मृदः अचिद्रूपता, तद्वदेव वस्तुत्वादेव ब्रह्मणः अचिद्रूपता प्राप्ता। अर्थात् ब्रह्म अचेतनम् इति इदानीं अंशद्वयम् एतेन प्राप्यते। ब्रह्मणः कारणत्वं
यत् कारकम् अर्थात् कारकेषु अन्यतमं भवति इति एकं, तेन किम् इति अग्रे उच्यते। तर्हि कारकत्वं ब्रह्मणः आयाति चेत् किम् इति चेत् अग्रे उच्यते। च कारकत्वम् इत्युक्तं तत् कथम् इति उच्यते। लोके घटादीनां कारणत्वेन कुलालादयः श्रूयन्ते दृश्यन्ते च, तादृशकुलालादिषु कर्तृत्वकारकमस्ति, नाम कर्तृकारकत्वं वर्तते। कुलालः कर्ता भवति, तथा च कर्तृत्वं तदेकं कारकं। तथा यथा तत्र घटस्य कारणेषु कुलालादिषु कर्त्रादिकारकभावः वर्तते, तद्वत् जगतः कारणीभूतस्य, नाम सत्यम् इति उक्ते सति कारणत्वं ज्ञायते, तर्हि ब्रह्म कारणं चेत् ब्रह्मण्यपि कर्तृत्वादि कारकत्वं भवितुमर्हति, कर्त्रादिकारकाणि ब्रह्मणि भवितुमर्हन्ति इत्यर्थः। अतः कर्तृत्वम् इत्यादि यानि कारकाणि आगतानि अथवा प्रसक्तानि तेषां निषेधः कर्तव्यः वर्तते। द्वितीयं तावत् अचेतनत्वम् इति यत् प्राप्तमस्ति ब्रह्मणः, तदपि निवारणीयमस्ति। अतः ब्रह्म न अचेतनं, ब्रह्म तु चेतनमेव। अतः चैतन्यमेव ब्रह्म, तद् वक्तव्यमस्ति। केवलं सत्यमिति विशेषणेन अयमर्थः न बोध्यते। सत्यमित्यनेन तत्र न विकारः, अर्थात् कारणमिति ज्ञायते, त्रिष्वपि कालेषु अबाध्यमानमिति ज्ञायते, किन्तु ब्रह्म चेतनमिति वा अथवा ब्रह्मणि एतादृशकारकाणि न सन्ति इति वा न ज्ञायते। तदर्थं ज्ञानमिति विशेषणम् उपात्तम्। तर्हि ज्ञानम् इति विशेषणेन ब्रह्मणः कारकत्व निवृत्तिः लभ्यते वा? यतः ज्ञानम् इत्युक्ते सत्यपि कर्तृसाधनं तत् कारकं ज्ञायते खलु इति ज्ञानपदेन तत्र ज्ञानक्रिया या वर्तते, ज्ञानक्रियायाः, ज्ञानमपि एका क्रिया, तस्याः क्रियायाः कर्तृत्वं ज्ञायते खलु इति तत्र आक्षेपः भवितुमर्हति। तदर्थं तस्य निवारणाय, अर्थात् ज्ञानमित्युक्ते कर्त्रादिकारकाणि निवारितानि भवन्ति। कुतः इति चेत् ज्ञानमित्युक्ते तत्र ज्ञानक्रियायाः कर्ता नोच्यते, तादृशकर्तृत्वादिकारकाणि अत्र न भवन्ति इति निषेद्धुम् अत्र उच्यते ज्ञानं ज्ञप्तिरवबोधः भावसाधनो ज्ञानशब्दः न तु ज्ञानकर्तृ ब्रह्मविशेषणत्वात् सत्यानन्ताभ्यां सह इत्युच्यते। अर्थात् ज्ञानमिति शब्दः ज्ञानमिति यदा विशेषणं स्वीकृतं तत्रापि कर्त्रादिकारकत्वं वर्तते इति आक्षेपः भवितुमर्हति। तदर्थं ज्ञानं ज्ञप्तिरवबोधः, अत्र भावसाधन भावार्थकः अत्र ज्ञानशब्दः स्वीक्रियते। अतः ज्ञानं नाम अत्र ज्ञप्तिः, अवबोधः, न तु ज्ञानरूपक्रियायाः कर्ता वा कर्म वा अन्यद्वा तन्न स्वीक्रियते। ज्ञानम् इत्युक्ते अत्र ज्ञानस्वरूपं स्वीक्रियते, तथा च स्वरूपं ज्ञानं, स्वरूपात्मकं ज्ञानमिदं, न तु ज्ञानरूपक्रियायाः कर्ता वा कर्म वा अन्यद्वा। अतः ज्ञप्तिरित्युच्यते भावार्थकः, भावसाधनः ज्ञानशब्दः, न तु ज्ञानकर्तृ। तथा च अत्र कर्त्रादिवाचक ज्ञानशब्दः न उपात्तः, अपि तु स्वरूपबोधक भावार्थक ज्ञानशब्दः अत्र स्वीकृतः। कुतः तत्र किमर्थं तत्र ज्ञप्तिः इति अर्थः स्वीक्रियते? ज्ञप्तिर्नाम तत्र अनुभवात्मकं ज्ञानं, स्वरूपात्मकं ज्ञानं, स्वरूपं ज्ञानं, तत् ज्ञानमेव तस्य स्वरूपम् इत्यर्थः। तर्हि तत् कथं स्वीक्रियते इति चेत् तत्र उच्यते ब्रह्मविशेषणत्वात् सत्यानन्ताभ्यां सह। अर्थात् सत्यम् अनन्तम् इति विशेषणद्वयम् इतोपि वर्तते। सत्यं ज्ञानमनन्तं ब्रह्म इत्यत्र ज्ञानविशेषणं विहाय सत्यमिति एकं विशेषणं वर्तते, पुनः अन्यत् अनन्तमिति विशेषणं वर्तते। तेनैव नाम तेन सह सामानाधिकरणं वर्तते इति कृत्वा ब्रह्मविशेषणत्वात् सत्यानन्ताभ्यां सह इदं ज्ञानमिति यद्विशेषणं सत्यम् अनन्तम् इति विशेषण द्वाभ्यां विशेषणाभ्यां सह पठितत्वात् अस्यापि ब्रह्मविशेषणत्वमेव भवितुमर्हति। नाम ब्रह्मविशेषणत्वादेव इदं नाम तत्र कर्तृत्वं वा अथवा अन्यद्वा विवक्षितं न भवति इत्यर्थः। अतः स्वरूपमेव तत्र सत्यमित्यत्रापि स्वरूपमेव उच्यते।
अनन्तमित्यत्रापि स्वरूपमेव उच्यते न तु कर्तृत्वादिकारकाणि उच्यन्ते तेनैव इदमपि ज्ञायते यत् ज्ञानशब्देनापि कर्तृत्वादिकारकाणि नोच्यन्ते इत्यर्थः अतः भाष्यकारेरुक्तं ब्रह्मविशेषणत्वात् सत्यानन्ताभ्यां सह अन्ययोर्विशेषणयोः स्वरूपार्थकत्वं चेत् ज्ञान इति विशेषणस्यापि विशेषण अन्यतमभूतस्य ज्ञान पदस्यापि स्वरूपवाचकत्वमेव भवेदित्यर्थः न हि सत्यता अनन्तता च ज्ञानकर्तृत्वे सति उपपद्यते सत्यता अनन्तता च अर्थात् ज्ञानस्य यदि कर्तृवाचकत्वं जन्मकर्तृत्वम् इति उच्यते कारकत्वम् उच्यते तदानीं अन्ययोः विशेषणयोः अर्थः न लभ्यते इत्यर्थः तस्य अन्वयः न भवति इत्यर्थः न हि सत्यता अनन्तता च अर्थात् सत्यत्वम् उच्यते ब्रह्मणः अनन्तरम् अनन्तत्वम् उच्यते सत्यता अनन्तता भावार्थकः अतः तादृशसत्यत्वम् अनन्तत्वं ज्ञानमिति शब्दस्य कर्त्रार्थकत्वम् यदि स्वीक्रियते तदानीं नोपपद्यते ब्रह्मणः ज्ञानकर्तृत्वेन हि विक्रियमाणं कथं सत्यं भवेत् अनन्तं च तत्र उच्यते ज्ञानकर्तृत्वं नाम कोऽर्थः ज्ञानकर्तृत्वं नाम ज्ञानं तदनुकूला क्रिया च तर्हि किं स्यात् तत्र त्रयं भवति त्रिपुटी इत्युच्यते ज्ञानमित्युक्ते ज्ञानं ज्ञेयं ज्ञाता इति त्रयं भवेत् तथा च ज्ञानम् इत्युक्ते अत्र क्रियात्मकं ज्ञानं स्वीकर्तव्यं यदि ज्ञानम् इत्यत्र कर्तृवाचकज्ञानशब्दः इति यदि उच्यते तदानीं तादृशकर्त्रा काचित् क्रिया क्रियते का क्रिया इति चेत् ज्ञानरूपा क्रिया तर्हि ज्ञानरूपक्रियायाः कर्ता अयम् इति भवति तदानीं कर्तृत्वम् अस्मिन् तस्य कर्तुः क्रिया तदेव ज्ञानं पुनः किञ्चित् ज्ञेयमिति स्यात् कुतः ज्ञानं सविषयकं भवति इति कृत्वा विषयः कश्चन वक्तव्यः तथा च विषय एव ज्ञेयशब्देन उच्यते ज्ञानेन विषयीक्रियमाणः तथा च अंशत्रयं प्राप्तं त्रिपुटी प्राप्ता इत्युच्यते त्रिपुटी इत्युच्यते तर्हि ज्ञानकर्तृ ब्रह्म इति यदि अर्थः उच्येत तदानीं ज्ञानं ज्ञेयं ज्ञाता इति त्रिपुटी स्यात् इत्यस्य कोऽर्थः द्वैतं स्यात् इत्यर्थः अत्र तु किमर्थमिदमागतमिति चेत् ब्रह्मणः अद्वितीयत्वबोधनाय तर्हि ब्रह्मणः अद्वितीयत्वमेव न बुद्धं स्यात् अथवा न उक्तं स्यात् तथा च तस्य अद्वैतहानिः इति प्रसङ्गः अतः भेदः आयाति अत्र यदि ज्ञानकर्ता इति उच्यते यतः कर्ता क्रियां विना कर्तुं न भवति एवमेव फलं विनापि न भवति तस्य विषयस्य विनापि न भवति अतः ज्ञानस्य यः कर्ता सः ज्ञानं करोति केन इति किं विषयकं ज्ञानं करोति एवमेव केन करणेन ज्ञानं करोति इत्येवं रूपेण कर्तृकारकम् अनन्तरं कर्मकारकं करणकारकम् इत्यादीनां सर्वेषामपि अपेक्षा भवति इत्यतः तद्द्वैतवाचकं भवति न तु अद्वैतं भवति इति कृत्वा भेदः अत्र उच्येत तथा च ज्ञानादिरूपेण यदि ब्रह्म परिणमते इत्युच्यते तदानीं ब्रह्मणः सत्यत्वं न भवति कुतः कर्ता तत्र कर्तृरूपेण ब्रह्म परिणमते इति जातं तथा च परिणामः यदि स्वीकर्तव्यः यदि स्वीक्रियते तदानीं ब्रह्मणः सत्यत्वं न भवति यतः पूर्वमुक्तं यद्रूपेण यन्निश्चितं तद्रूपं न व्यभिचरत् तत् सत्यमिति तथा च परिणामः यदि अस्ति तर्हि तत् व्यभिचरति इत्यर्थः व्यभिचरत् सत्यं न भवति अतः परिणमते यत् तत् सत्यं न भवति तथा च ज्ञानम् इति शब्देन कर्तृत्वं स्वीकर्तुं न शक्यते न हि सत्यता अनन्तता च ज्ञानकर्तृत्वे सति उपपद्यते ज्ञानकर्तृत्वेन हि विक्रियमाणं कथं सत्यं भवेत् अनन्तं च किञ्च लोके ज्ञानमित्युक्ते सति कोऽर्थः भवति लौकिकज्ञानानि अन्तवन्ति नाम तेषाम् अन्तः परिच्छिन्नत्वं वर्तते देशतः कालतः वस्तुतश्चेति तथा च परिच्छिन्नत्वं तु ज्ञानस्य वर्तते तर्हि ज्ञानम् उत्पद्यते नश्यति तथा च किं स्यात् तस्य कर्तृत्वमपि तथैव स्यात् तर्हि उत्पद्यते नश्यति इत्येवं रूपेण परिच्छिन्नत्वमपि ब्रह्मणः उक्तं स्यात्
किन्तु परिच्छिन्नत्वनिवारक परिच्छिन्नत्वव्यावर्तनायैव अग्रे पुनः अनन्तमिति विशेषणं स्वीकृतं वर्तते। अतः तादृश आनन्त्यं ब्रह्मणः अपरिच्छिन्नत्व रूपं ब्रह्मणः न स्यात्, अपरिच्छिन्नत्वं न स्यात् ब्रह्मणः। अतः कथं वा ब्रह्म सत्यं स्यात् ज्ञानादिरूपेण विक्रियमाणं, किञ्च अनन्तं च कथं स्यात्? कुतः ज्ञानं तत्र लौकिकज्ञानमिति यदि क्रियारूपज्ञानं तस्य कर्तृत्वम् इति यदि स्वीक्रियते तदानीम् अन्तवत्वं च ब्रह्मणः स्यात्। यद्धि न कुतश्चित् प्रविभज्यते तदनन्तं। अनन्तम् इति शब्दस्य कोऽर्थः? तदग्रे यद्यपि उच्यते, इदानीं मध्ये संक्षेपेण उच्यते अनन्तम् इति शब्दस्य भेदः नाम भेदरहितम् इत्यर्थः। यद्धि न कुतश्चित् प्रविभज्यते, प्रविभज्यते नाम भिद्यते इत्यर्थः। न कुतश्चित् प्रविभज्यते, यस्मात् कस्माच्चिदपि न भिद्यते, यस्य भेदो नास्ति इत्यर्थः। तथा च भेदप्रतियोगित्वं नास्ति इत्यर्थः। यद्धि न कुतश्चित् प्रविभज्यते तदनन्तम्। तथा च भेदः त्रिविधः तदग्रे वक्ष्यते। तादृशभेदत्रय भेदत्रयस्य प्रतियोगी न भवति इत्यर्थः। तर्हि भेदत्रय अप्रतियोगित्वं तदेव आनन्त्यं ब्रह्मणः। तदिदानीं स्वीकर्तुं न शक्यते। कुतः? ज्ञानकर्तृत्वे च ज्ञेयज्ञानाभ्यां प्रविभक्तम् इति अनन्तता न स्यात्। यदि आनन्त्यं स्वीकर्तव्यं ब्रह्मणः तर्हि ज्ञानकर्तृत्वं न स्वीकर्तव्यं। कुतः? यदि ज्ञानकर्तृत्वं स्वीक्रियते तदानीं ज्ञानकर्तृत्वे च ज्ञेयज्ञानाभ्यां प्रविभक्तम्। कर्ता क्रियया करणेन कर्मणा वा कर्मणा च सः प्रविभज्यते, भिद्यते। कोऽर्थः? यः ज्ञाता सः ज्ञानं न, यः ज्ञाता सः ज्ञेयं न, यः ज्ञाता सः ज्ञानकरणमपि न। एवं रीत्या प्रविभागः स्वीकर्तव्यः भवति, भेदः स्वीकर्तव्य एव भवति। किञ्चित् ज्ञेयमिति ज्ञातृभिन्नं किञ्चित् वर्तते, तदानीमेव तस्य ज्ञेयस्य ज्ञाता कश्चन सिद्ध्यति। एवमेव तादृशज्ञात्र क्रियमाणं यज्ञानं तदपि ज्ञातृभिन्नमेव भवति। तथा च ज्ञातृभिन्नं ज्ञेयं, ज्ञातृभिन्नं ज्ञेयं, ज्ञातृभिन्नं ज्ञानं, तथा च त्रिपुटी आगता। त्रिपुटी आगता नाम ज्ञातृभिन्नः कश्चन स्वीकर्तव्यः। तदस्ति चेत् अस्य आनन्त्यं न सिद्ध्यति। अतः ज्ञानकर्तृत्वं स्वीकर्तुं न शक्यते। ज्ञानकर्तृत्वे च ज्ञेयज्ञानाभ्यां प्रविभक्तमिति, प्रविभक्तं नाम भिन्नं भवति तत्। अतः भेदादिकरणं भवति इति कृत्वा अनन्तता न स्यात्। तस्य ब्रह्मणः आनन्त्यं न स्यात्, अपरिच्छिन्नत्वं न स्यात्। कुतः एवम् आग्रहः इति चेत् ब्रह्मणः आनन्त्ये अथवा ब्रह्मणः एवं रूपेण अपरिच्छिन्नत्वे श्रुतिप्रमाणानि सन्ति इत्यर्थः। यत्र नान्यद्विजानाति स भूमा अथ यत्र अन्यद्विजानाति तदल्पम् इति श्रुत्यन्तरात्। तत्र कर्तृत्वस्य कर्तृत्वं कर्मक्रियानिरूपितं भवति। कर्मणा निरूप्यते, क्रियया निरूप्यते कर्तृत्वं। तथा च कर्तृत्वं यदि स्वीक्रियते तदानीं कर्तुः भेदः भवति कर्मणा क्रियया च। तादृशभेदः नास्ति ब्रह्मणि इति इयं श्रुतिर्वदति। यत्र नान्यद्विजानाति स भूमा। भूमा इति शब्दः इदम् उपनिषद्वाक्यं वर्तते। तत्र बहोः भावः इति तस्य विग्रहः। भूमा इत्यत्र बहोः भावः इत्युक्ते आधिक्यम् इत्यर्थः। भूमा इत्युक्ते महदित्यर्थः, आधिक्यं, निरतिशयं महदित्यर्थः। यथा ब्रह्मशब्दस्य अर्थः स एव भूमा इति शब्दस्य अर्थः। बहोः भावः इति विग्रहे कृते सति पृथिव्यादिश्च इमनिज्वा इति सूत्रेण भावार्थे इमनिच् प्रत्ययः, अनन्तरं बहु प्लस् इमन् इति भवति। तदानीं बहोर्लोपो तत्र भूय बहोः इति बहोर्लोपो भूच बहोः इति सूत्रं। तेन सूत्रेण इकारस्य लोपः भवति। तदानीं बहुस्थाने भू इत्यादेशे सति भूमन् इति शब्दः सिद्ध्यति। तत्र उपनिषत्सु नारदः सनत्कुमारं पृच्छति, सोऽयं भगवः शोचामि तं मा भगवान् शोकस्य पारं तारयतु
इति नारदः ब्रह्म ज्ञातुमिच्छति। अन्यत् सर्वं जानामि किन्तु तन्न जानामि यत् शोकस्य पारम्। अतः तद्वद यज्ञात्वा मम शोकस्य नाशः स्यात् इति। तदानीं सः सनत्कुमारः भूमनः उपदेशं करोति। तत्र वदति यत्र नान्यद्विजानाति, तत्र इदं वाक्यं लक्षणपरकमस्ति, भूम्नः लक्षणपरकमस्ति। किं तत् इति चेत् यत्र नान्यद्विजानाति स भूमा, यत्र अन्यन्न विजानाति, अन्यस्य नाम ज्ञातुम् अन्यदेव नास्त्येव तदेव भूमा। अथ यत्र अन्यद्विजानाति तदल्पम्। अत्र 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 यत्र इति शब्दो वर्तते, यत्र इत्यस्य यदित्यर्थः। यद् न अन्यद्विजानाति स भूमा, यदन्यद् न विजानाति, यदन्यद्विजानाति तदल्पम्। भूमा अनन्तरम् अल्पम्, विरुद्धार्थकशब्दद्वयम् अत्र प्रयुज्यते। यत्र अन्यद् न विजानाति स भूमा इत्युक्ते तदत्यन्तम् अधिकं, तदत्यन्तं महत्, तदेव ब्रह्म इत्यर्थः। यत्र अन्यद् विजानाति अर्थात् एतस्मादपेक्षया अन्यस्य ज्ञानं यत्र भवति तदल्पं। तदल्पं नाम तत् प्रविभक्तम् अर्थात् द्वैतम् इत्यर्थः, भेदभिन्नम् इत्यर्थः। अतः तदल्पम्। अनन्तरं तदेव भूमा एव सुखम् इति अनन्तरम् उच्यते। यो वै भूमा तत् सुखम्। तर्हि अत्र महत्त्वमपि उक्तं भवति, आनन्दरूपत्वमपि उक्तं भवति। अतः इयं या भूमा तद् ब्रह्मैव इति ज्ञायते। तथा च नारदाय सनत्कुमारस्य उपदेशः। तथा च अत्र किम् उक्तं? द्वैतप्रतिषेधः अत्र कृतः, अन्यस्य दर्शनस्य प्रतिषेधः अत्र कृतः, आत्मभिन्नस्य दर्शनस्य प्रतिषेधः कृतः। यत्र नान्यद्विजानाति स भूमा इत्यनेन। यत्र अन्यद्विजानाति तदल्पम् इत्युक्तम्। अल्पं तु ब्रह्म भवितुं नार्हति, अतः अपरिच्छिन्नत्वं ब्रह्मणः उच्यते। अल्पं चेत् तत् सुखमपि न भवति, यतः तत्र अग्रे उक्तं यो वै भूमा तदमृतं अनन्तरं तत् सुखमित्यपि। अतः सुखत्वम् उच्यते तस्य इति चेत् सुखत्वं तस्य न भवति अल्पस्य। अल्पं कदापि सुखरूपं न भवति। अतः महतः एव सुखरूपत्वं वक्तव्यं, सुखमित्युक्तं, न तु तस्मिन् सुखमस्ति इति, तदेव सुखमित्युक्तम्। अतः यदल्पं तन्मर्त्यम् इत्यपि उच्यते अग्रे। यदल्पं तन्मर्त्यं, यदल्पं भवति तत् यद् भेदभिन्नं वर्तते तत् मर्त्यं। मर्त्यं नाम विनाशी। तेन किम् उच्यते? सत्यत्वमपि उक्तं भवति। तथा च ब्रह्मणः सत्यं नाम ब्रह्म सत्यं। कुतः? अल्पं नास्ति तत्, अल्पं चेदेव तत् मर्त्यं भवति। इदं तु न अल्पम्, अतः न मर्त्यं। तथा च सत्यम् इति उक्तं भवति। अनन्तरं यो वै यत्र नान्यद् विजानाति स भूमा। अनन्तरं भूमा नाम व्यापकमित्यर्थः। तर्हि व्यापकत्वम् अपि उक्तम्, अपरिच्छिन्नत्वम् उक्तं भवति। न अन्यद्विजानाति इत्यनेन भेदः नास्ति इत्यपि उक्तं भवति। भेदः नास्ति नाम भेदप्रतियोगित्वं नास्ति, तदेव अपरिच्छिन्नत्वं, तदेव आनन्त्यं। किञ्च भूम्नः सुखस्वरूपत्वमपि उच्यते अग्रे, अतः आनन्दरूपत्वमपि ब्रह्मणः उक्तं भवति। इत्येवं रूपेण सच्चिदानन्दरूपत्वम् उक्तं भवति भूम्नः। अतः भूमाशब्देन इदमुच्यते इति कृत्वा अन्यप्रविभक्तम् इदं न, तथा च भेदः अत्र भेदप्रतियोगित्वमत्र निराकृतं वर्तते इति कृत्वा इदमेव प्रमाणं भवति आनन्त्ये, ब्रह्मणः आनन्त्ये। अथ यत्र अन्यद्विजानाति तदल्पम् इति श्रुत्यन्तरात्। नान्यद्विजानाति इति विशेषप्रतिषेधात् आत्मानं विजानाति इति चेत्। इदानीं प्रश्नः, अस्तु ज्ञानक्रिया कर्तृत्वं ब्रह्मणः नास्ति इत्युच्यते, अतः ब्रह्मणः वस्तुतः तत्र अनन्तत्वाभावेपि न अन्यद्विजानाति इति विशेषप्रतिषेधात् अन्यन्न विजानाति इत्युक्तं खलु। विशेषेण प्रतिषेधः कृतः वर्तते इत्येतत् नाम निषेधः कृतः अस्ति। किमिति? न अन्यद्विजानाति अर्थात् स्वभिन्नं किञ्चिन् न जानाति एतावदेव अवगम्यते। एतेन स्वात्मानं विजानाति इति तु स्वीकर्तुं शक्यते इत्याशयः। स्वात्मानं विजानाति कुतः? न अन्यद्विजानाति विशेषप्रतिषेधात् आत्मानं विजानाति इति चेत् तर्हि आत्मानं विजानाति इति तु वक्तुं शक्यते। अतः न विजानाति इत्युक्ते ज्ञानकर्तृत्वसामान्यस्य निषेधः अत्र न कृतः, अपि तु अन्यविषयकज्ञानस्य कर्तृत्वं प्रतिषिद्धम् इत्यर्थः। स्वभिन्न
विषयकज्ञानकर्तृत्वमेव निषिध्यते न तु ज्ञानकर्तृत्वसामान्यं प्रतिषिध्यते अत्र। अतः स्वात्मविषयकज्ञानस्य कर्तृत्वम् आत्मनः भवतु इत्याशयः। अर्थात् स्वात्मानं जानाति इति स्वीक्रियताम्। नान्यद्विजानाति इति विशेषप्रतिषेधात् आत्मानं विजानाति इति चेत् न तत् निराक्रियते भूमलक्षणविधिपरत्वाद् वाक्यस्य। अर्थात् भूमानं भगवो विजिज्ञास इति भूम्नः स्वरूपं तत्र स्वरूपजिज्ञासया तत्र प्रश्नः पृष्टः। भूमानं भगवो विजिज्ञास इति, तथा च लक्षणमत्र जिज्ञासितम् इति कृत्वा इदं वाक्यं प्रवृत्तमस्ति। किमिति यत्र नान्यद्विजानाति स भूमा इति। अतः लक्षणपरकम् इदं वाक्यम्। अतः न स्वज्ञातृत्वपरम्, अर्थात् स्वविषयकज्ञातृत्वं भूम्नि वर्तते इति वक्तुम् इदं वाक्यं नागतम्। अस्य वाक्यस्य अत्र तात्पर्यं न, अपि तु भूम्नः लक्षणं वक्तव्यमस्ति। तर्हि भूम्नः लक्षणं नाम स्वरूपं वक्तव्यं भवति। अतः भूमलक्षणविधिपरत्वाद् वाक्यस्य स्वविषयकज्ञानस्य कर्तृ ब्रह्म इति वक्तुम् इदं नागतमस्ति। अतः अस्य वाक्यस्य अयमर्थः स्वीकर्तुं न शक्यः। तदेवोच्यते यत्र नान्यत् पश्यति इत्यादि भूम्नः लक्षणविधिपरं वाक्यम्। यत्र नान्यद्विजानाति, नान्यत् पश्यति, नान्यत् शृणोति, नान्यत् जिघ्रति इत्यादिकम् उक्तम्। तथा च एतत् सर्वमपि यत्र नान्यत् पश्यति इत्यादि भूम्नः लक्षणविधिपरं वाक्यम्। यथा प्रसिद्धमेव अन्यो अन्यत् पश्यति इत्येतत् उपादाय यत्र तन्नास्ति स भूमा इति भूमस्वरूपं तत्र ज्ञाप्यते अन्यग्रहणस्य प्राप्तप्रतिषेधार्थत्वात् न स्वात्मनि क्रियास्तित्वपरं वाक्यम्। एकस्य वाक्यस्य एकस्मिन्नेव अर्थे तात्पर्यं वक्तव्यम्, अर्थद्वयं न वक्तुं शक्यते। तथा च अत्र किमुच्यते अत्र यत्र नान्यद्विजानाति स भूमा इति वाक्यं भूम्नः लक्षणं किमिति जिज्ञासायाम् उक्तं प्रतिवचनं वर्तते। अतः यत्र नान्यत् पश्यति इत्युक्ते सति यथा लोके तत्र प्रसिद्धं वर्तते अन्यः अन्यत् पश्यति इति। रामः घटं पश्यति इत्युक्ते रामः घटात् भिन्नः, तर्हि घटात् भिन्नः रामः स्वभिन्नं घटं पश्यति। तथा च अन्यः अन्यत् पश्यति। यः द्रष्टा सः दृश्यपदार्थात् भिन्नः, दर्शनम् इति कर्मापि तस्मात् भिन्नम्। अतः द्रष्टा दृश्यं स्वभिन्नं दृश्यं पश्यति। तथा च तत्र भेदो वर्तते। यः द्रष्टा तस्य द्रष्टव्यपदार्थात् भेदो वर्तते इति लोके अस्ति। तथा च तदेव अनुवदति श्रुति। यथा प्रसिद्धमेव अन्यो अन्यत् पश्यति इत्येतदुपादाय श्रुतिः तद् अनुवदन्ति यत्र तन्नास्ति। एवं रूपेण लोके यथा दर्शनव्यापारः भवति, दर्शनव्यापारः यथा लोके भिन्नवस्तुष्वेव भवति, द्रष्टा द्रष्टव्यं दर्शनम् इति त्रिपुटीयुक्तं भवति, न तथा अत्र वर्तते इति तस्य प्राप्तस्य भेदस्य प्रतिषेधाय अत्र इदं वाक्यं प्रवृत्तम्। यत्र न अन्यद्विजानाति, अतः प्राप्त भेदस्य प्रतिषेध एव अनेन क्रियते, न तु स्वात्मनि तादृशक्रिया वर्तते इति वा, अथवा स्वात्मविषयक अथवा आत्मविषयक क्रियायाः कर्तृत्वं वा अत्र न विवक्षितमस्ति। अतः यथा प्रसिद्धमेव अन्यो अन्यत् पश्यति इत्येतदुपादाय यत्र तन्नास्ति सः भूमा इति भूमस्वरूपं तत्र ज्ञाप्यते अन्यग्रहणस्य प्राप्तप्रतिषेधार्थत्वात्। इत्युक्ते अन्यग्रहणम् इति यद्वर्तते, अन्यग्रहणं प्राप्तं कुतः? लोके यः कश्चन यत्किञ्चित् जानाति ज्ञेयविषयात् तस्य भेदः प्रसिद्धः। अतः विजानाति इत्युक्ते अर्थः भवति भेदः अस्ति इति जानाति। अतः अन्यग्रहणस्य प्राप्तप्रतिषेधार्थत्वात् प्राप्तं तस्य प्रतिषेधः अत्र क्रियते। तदर्थमेव वाक्यं प्रवृत्तं, तदेव तस्य प्रयोजनं। प्राप्तप्रतिषेधार्थत्वा अर्थो नाम अत्र प्रयोजनं, प्राप्तप्रतिषेध एव अस्य वाक्यस्य तात्पर्यम् अथवा प्रयोजनम्। अतः न स्वात्मनि क्रियास्तित्वपरम्। नाम एकेनैव वाक्येन तत्र स्वभिन्न अथवा अन्यं न पश्यति इति निषेधः, किञ्च स्वात्मानं पश्यति इति अर्थद्वयं स्वीकर्तुं न शक्यते। तथा च
न किमपि सः भेदं न पश्यति इत्येव तत्र निषेध एव अर्थः स्वीकर्तव्यः, न तु स्वात्मविषयकज्ञानक्रियायां कर्तृत्वमपि। अतः एक एव अर्थः स्वीकर्तव्यः, सः अर्थः अन्य नाम प्राप्तः यः अन्य अन्यविषयक प्राप्तं यत् कर्तृत्वम् अथवा दृश्यत्वं तत् तादृश स्वभिन्नविषयकज्ञानकर्तृत्वम् अत्र निषिध्यते। इत्युक्ते प्राप्तं तदेव निषिध्यते, न तु स्वस्मिन् पुनः तादृशकर्तृत्वम् अस्ति इति। अतः प्राप्तप्रतिषेधार्थत्वात् न स्वात्मनि क्रियास्तित्वपरम्। किञ्च किमर्थं स्वात्मनि क्रियास्तित्वं न स्वीक्रियते अत्र इति चेत् स्वात्मनि च भेदाभावात् विज्ञान अनुपपत्तिः। कोऽर्थः? अत्र द्रष्टा कः? आत्मैव। दृश्यं किं भवति तर्हि? इदानीं स्वात्मानं पश्यति, स्वात्मानं जानाति इत्युक्ते अत्र क्रिया ज्ञानरूपक्रिया, तस्याः क्रियायाः कर्ता कः भवति? ज्ञाता एव। स्वयं जानाति इत्युक्ते स्वात्मानं जानाति इत्युक्ते किं भवति? आत्मा आत्मानं पश्यति, आत्मा आत्मानं जानाति इत्युक्ते कोऽर्थः भवति? आत्मैव कर्म। तर्हि कर्तृत्वं कर्मत्वम् उभयमपि एकस्मिन्नेव विषये न सम्भवति तयोः विरोधात्। यतः तत्र अन्यत्र विद्यमान परसमवेतक्रियाफलशालित्वं कर्मत्वम् इति कर्मणः लक्षणं। तर्हि परसमवेतक्रियाफलशालित्वं स्यात् कर्मणि। अत्र परत्वं यदि स्यात् तदानीं स्वात्मनि कर्मत्वं कर्तृत्वम् उभयमपि स्वीकर्तुं न शक्यते। तर्हि स्वात्मनि स्वात्मन्येव स्वात्मा एव कर्म, स्वात्मा एव ज्ञाता इति उभयमपि एकत्र भवितुं नार्हति। स्वात्मनि च भेदाभावात्, अत्र आत्मा अनन्तरं ब्रह्म एतदुभयमपि भिन्नं न। अतः उभयोः भेदाभावात् आत्मा आत्मानं पश्यति इति वक्तुं न शक्यते। पश्यति इत्युक्ते जानाति इत्यर्थः। तथा च स्वात्मनि भेदाभावात् विज्ञान अनुपपत्तिः। तर्हि विज्ञानं चेत् तत् किं भवति? विज्ञानस्य कर्तृत्वं यदि उच्यते तर्हि विज्ञानस्यापि भेदः वक्तव्यः, विज्ञेयस्यापि भेदः वक्तव्यः। एतादृशभेदभिन्नत्वम् अस्य स्वीकर्तव्यं। वस्तुतः अत्र आत्मपरमात्मनोः भेदः नास्ति इति विवक्षितत्वात् स्वात्मनि कर्तृत्वकर्मत्वयोः उभयोः अपि सहावस्थानं विरुध्यते इति कृत्वा स्वात्मानं जानाति इति वक्तुं न शक्यते। अनेन वाक्येन स्वात्मानं जानाति इति वक्तुं न शक्यते। अतः अस्य वाक्यस्य कथं व्याख्यानं कर्तव्यं? यत्र नान्यद्विजानाति स भूमा इति भूम्नः स्वरूपं प्रतिपादयितुमिदमागतमस्ति। अतः प्रसक्तं किं? लोके अन्यः अन्यद्विजानाति इति। अत्र तादृशभेदो नास्ति इति तावदेव अत्र निषेध एव अस्य वाक्यस्य निषेधे एव तात्पर्यम् इति व्याख्यानं कर्तव्यं, ज्ञातव्यम्। आत्मनश्च विज्ञेयत्वे ज्ञातप्रभावप्रसङ्गः। पश्यन्तु, आत्मनः विज्ञेयत्वं कुतः न सिद्ध्यति इति एकः दोषः तत्र प्रदर्शितः। किमिति? कर्तृत्वकर्मत्व उभयोरपि एकत्र अवस्थानं न भवति विरोधादित्युक्तम्। द्वितीयमुच्यते, यदि आत्मा विज्ञेयः भवति अर्थात् ज्ञानरूपक्रियायाः विषयः भवति इति यदि उच्यते। आत्मा आत्मानं जानाति इत्यस्य कोऽर्थः? आत्मानं जानाति इत्युक्ते आत्मनः एव विषयत्वम् आगतम्। तर्हि आत्मनः यदि विषयत्वं स्वीक्रियते, विज्ञेयत्वं स्वीक्रियते, तदानीं यद्यद् विज्ञेयं तद्भिन्नः कश्चन कर्ता भवति इत्यस्ति लोके। तर्हि ज्ञातृभावप्रसङ्गः नाम कर्म वा भवितुमर्हति, कर्ता वा भवितुमर्हति आत्मा। इदानीं कर्मत्वं यदि आत्मनः स्वीक्रियते तर्हि कर्ता कः? नाम ज्ञाता कः? तथा च किं भवति? ज्ञाता एव नास्ति इति भवति। ज्ञातृभावे ज्ञानमेव न स्यात्। तर्हि आत्मा आत्मानं पश्यति इति कथम्? ज्ञेयत्वेनैव विनियुक्तत्वात्। कुतः? आत्मा इदानीं ज्ञेयः, ज्ञेयश्चेत् ज्ञाता न भवति, ज्ञाता चेत् ज्ञेयो न भवति। तर्हि इदानीम् आत्मा आत्मानं जानाति इति स्वीक्रियते। तत्र ज्ञेयत्वं यदि आत्मनः स्वीकृतं तर्हि ज्ञेयत्वेनैव तस्य विनियुक्तत्वात् तस्मिन्नेव समये सः ज्ञातापि न भवितुमर्हति। अतः इदानीं ज्ञातृभावे तस्य ज्ञानमेव न स्यात् इति आपत्तिः। कुतः एवं? यतः आत्मा एकः, आत्मा अनेकश्चेत् एवं वक्तुं शक्यते स्म। अन्यः आत्मा अन्यम् आत्मानं पश्यति इति। आत्मनः एकत्वं प्रतिपाद्यते। इदमेव समग्र उपनिषदां तात्पर्यमस्ति, एकमेवाद्वितीयं ब्रह्म इति। तथा च ब्रह्मणः अद्वितीयत्वं श्रुत्या तत्र षड्विधतात्पर्यलिङ्गैः
निर्णीतं वर्तते। अतः एक एव आत्मा ज्ञेयत्वेन ज्ञातृत्वेन च उभयथा भवति इति चेन्न। तत्र अग्रे आशंका क्रियते, आत्मनः एकत्वेपि एक एव आत्मा ज्ञेयोऽपि भवति ज्ञातापि भवति इति स्वीक्रियताम् इति अग्रे आशंका। तदेव उच्यते, एक एव आत्मा ज्ञेयत्वेन ज्ञातृत्वेन च उभयथा भवति इति चेन्न। पूर्वं किमुक्तम्? एकत्वात् आत्मनः, आत्मनः एकत्वे एव उपनिषदां सर्वेषां तात्पर्यमस्ति। तादृशस्य एकस्य आत्मनः अनेकत्वं स्वीकर्तुं न शक्यते। अतः एकस्यैव कर्तृत्वं कर्मत्वम् उभयमपि स्वीकर्तुं न शक्यते विरोधात् इति यदा उक्तं सिद्धान्तिना, तदानीं मध्ये आशंका क्रियते, तर्हि एकत्वेपि आत्मनः तस्यैव ज्ञेयत्वं तस्यैव ज्ञातृत्वम् इति उभयथा भवितुमर्हति खलु इति चेत् तदानीम् उच्यते, तथा उभयमपि स्वीकर्तुं न शक्यते। कुतः? युगपद् अनंशत्वात्। अनंशत्वात् नाम निरवयत्वात् इत्यर्थः। अंशो नाम अवयवः। तत्र उपनिषत्सु आत्मा निरवयवः इति प्रतिपाद्यते। निष्कलो निरञ्जनः इत्यादि श्रुतिवाक्यानि सन्ति। तथा च निष्कलो नाम निरवयवः इत्यर्थः, निरंशः इत्यर्थः। आत्मनः निरंशत्वादेव नाम निरवयवत्वादेव तस्य अंशः भवितुं नार्हति। तर्हि अंशतः ज्ञातृत्वम् अंशतः ज्ञेयत्वम् इति उभयमपि अंशतः स्वीकर्तुं न शक्यते आत्मनः निरंशत्वादेव। न हि निरवयवस्य युगपज्ञेयज्ञातृत्व उपपत्तिः। तर्हि यद् निरवयवं तद् युगपदेव ज्ञातापि भवति ज्ञेयमपि भवति इति वक्तुं न शक्यते निरवयवत्वादेव। आत्मनश्च घटादिवद् विज्ञेयत्वे ज्ञानोपदेश अनर्थक्यम्। किञ्च आत्मा इदानीम् आत्मानं जानाति इत्यत्र आत्मनः एव ज्ञानरूपक्रियायाः कर्मत्वम् उक्तं भवति, तथा च ज्ञेयत्वम् उक्तं भवति। यदि आत्मनः ज्ञेयत्वम् उच्यते नाम आत्मा जानाति इति, तदानीं घटादिवद् विज्ञेयत्वे, यथा रमेशः घटं जानाति इत्युक्ते रमेशस्य ज्ञानविषयः जातः घटः, तथा च ज्ञेयः जातः, रमेशेन ज्ञेयः जातः घटः। तादृश घटादिवद् विज्ञेयत्वे एवं रूपेण आत्मनः ज्ञेयत्वम् यदि उच्यते तदानीं ज्ञानोपदेश अनर्थक्यम्। न हि घटादिवत् प्रसिद्धस्य ज्ञानोपदेश अर्थवान्, अर्थात् तस्य प्रसिद्धिः आगता। सः ज्ञेयः इत्युक्ते कोऽर्थः? प्रमाणान्तरेण जानाति इत्यर्थः। आत्मा नाम घटं कथं पश्यति? कश्चन चक्षुरादि प्रमाणेन अथवा प्रत्यक्षादि प्रमाणेन जानाति। तद्वत् आत्मनः अपि प्रसिद्धिः आगता। प्रसिद्धिर्नाम प्रमाणान्तरविषयत्वम् आगतम्। प्रमाणान्तरविषयत्वं यदि उच्यते ब्रह्मणः, तर्हि उपनिषदां वैयर्थ्यप्रसङ्गः। कुतः? आत्मा प्रमाणान्तरेण नाम शब्दप्रमाणं विना, उपनिषत्प्रमाणं विना अन्यप्रमाणेन आत्मा न ज्ञायते इति कृत्वैव उपनिषदः प्रवृत्ताः। तादृश उपनिषदां वैयर्थ्यप्रसङ्गः स्यात्। उपदेश आनर्थक्यम् अर्थात् तत्त्वमसि इति उपदेशानर्थक्यं स्यात्। तत्त्वमस्यादि महावाक्यानि बहूनि बहुवारम् उच्यन्ते, उपदिश्यन्ते। तर्हि एवं रूपेण यदि आत्मा आत्मानमेव ज्ञातुं शक्नोति, तर्हि अयम् उपदेशः कुतः? उपदेशः कुतः भवति इति चेत् न जानाति इति कृत्वा भवति। तर्हि इदानीम् उपदेशानर्थक्यप्रसङ्गोऽपि स्यात्। अतः ज्ञानोपदेशो न अर्थवान् भवितुमर्हति। घटादिवत् प्रसिद्धस्य नाम किम् उपदिश्यते? अज्ञातार्थः उपदिश्यते। अतः अज्ञातार्थ ज्ञापकः वेदभागः। तर्हि अज्ञातं ज्ञापयेत्, तदानीमेव तस्य प्रामाण्यं भवति। अनधिगत अबाधितार्थ विषयक ज्ञानत्वं प्रमात्वम् इत्युच्यते। तदानीमेव तस्य प्रमात्वं भवति। प्रमाणान्तरेण अज्ञातः विषयः तेन बोध्यः, तदानीमेव तस्य प्रामाण्यं भवति, अथवा प्रमा इत्युच्यते, प्रामाण्यं तस्य भवति। इदानीं तु घटादिवत् प्रसिद्धस्य पुनः उपदेशः क्रियते चेत् तस्य अनुवादत्वप्रसङ्गः, अनुवादः इति स्यात्, तस्य प्रामाण्यं न भवति। अतः घटादिवत् प्रसिद्धस्य ज्ञानोपदेशो न अर्थवान्। तस्मात् ज्ञातृत्वे सति आनन्त्य अनुपपत्तिः। अतः ज्ञातृत्वं ज्ञानम् इति शब्दस्य ज्ञाता इति यदि अर्थः स्वीक्रियते, तदानीम् एवं रूपेण अपरिच्छिन्नत्वम् आत्मनः वक्तुं न शक्यते इति अत्रैव स्थापयामः। पुनः श्वः अग्रे पश्यामः। प्रश्नः अस्ति चेत् प्रष्टुं शक्नुवन्ति। नो चेत् समापयामः। श्वः वर्गः भविष्यति वा? शनिवासरः अस्ति। श्वः वर्गः भविष्यति इति तैः सूचितमस्ति पूर्वमेव, अस्मिन् वासरे कर्तुं शक्यते इति। अस्तु, धन्यवादः।
ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्तिः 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 धन्यवादः स्थापकाय च धर्मस्य सर्वधर्मस्वरूपिणे अवतारवरिष्ठाय रामकृष्णाय ते नमः। रामकृष्णाय ते